गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरो परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो वागर्थाविव संपृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ उपप्लुतं पातु मदो मदोद्धतैस्त्वमेव विश्वं भर विश्वमीशिषे ऋतेरवे क्षालयितुं क्षमेतकः क्षपातमस्काण्डमलीमसं नभः। यथा ह्या उक्तम् अद्य माघविषये पाठः अस्ति। इदं पद्यं माघस्य शिशुपालवधं नाम काव्यात् स्वीकृतम्। अत्र नारदः श्रीकृष्णं स्तौति, सा स्तुतिः अतीव रम्या भवति। पुनः भीष्मोऽपि तत्र श्रीकृष्णं स्तौति। सर्वाः स्तवाः स्तुतयः अत्यन्तं रोचन्ते मह्यं, यतोहि भगवतः गुणाः अनन्तकल्याणगुणाः इति उच्यन्ते, ते तत्र प्रस्तूयन्ते इति कृत्वा सर्वेषु काव्येषु एतद् वस्तु भक्तेभ्यः साधकेभ्यः अपि उपयुक्तं भवति इति। मल्लिनाथः एकं वदति, प्रत्येकं काव्यस्य एतद् भवति किल, तत्र व्याख्यानं करोति सः, तत्र प्रारम्भे वदति काव्यालापांश्च वर्जयेत् इति काचित् उक्तिरस्ति। यतोहि काव्यालापाः मनः हरन्ति, मनः चञ्चलं, चञ्चलं हि मनः कृष्ण इति अर्जुनः वदति किल, चञ्चलं मनः इतोपि चञ्चलं कारयन्ति काव्यानि। अतः काव्यानाम् अधिकं पाठः न भवेत् इति साधक जीवनं ये यापयन्ति ते न इच्छन्ति काव्यानि, किन्तु उत्तमानि काव्यानि भवन्ति, यथा रघुवंशः, रघुवंशं, कुमारसम्भवम् इत्यादीनि, तानि काव्यानि सर्वैः पठनयोग्यानि एव। तेषु उत्तमवस्तु स्वीकृत्य उत्तमरीत्या च व्यवहारः भवति, तत्र निर्वाहः भवति इति कृत्वा तेषां पाठः तु अवश्यं कर्तुं शक्यः इति मल्लिनाथेन उच्यते। यदि ते तानि सत्काव्यानि न सन्ति तर्हि सः कुतः लिखेत्? केवलं सत्काव्यानामेव सः व्याख्यां कृतवान् इति, एतानि काव्यानि उत्तमकाव्यानि इति उक्तम्। विशेषतया मल्लिनाथः पञ्चमहाकाव्यानां कृतवान्, एवं नैषधीयस्य अपि कृतवान् इति मन्ये व्याख्यां। पञ्चमहाकाव्यानां विषये मया प्रस्तावः न कृतः, अधुना किञ्चित् प्रस्तूय अग्रे गच्छामि। तत्र कालिदासस्य द्वे काव्ये, महाकाव्ये स्तः, रघुवंशं कुमारसम्भवं च, पुनः किरातार्जुनीयं तृतीयं महाकाव्यम्, अद्य वयं चतुर्थं महाकाव्यं पठामः। महाकाव्यस्य लक्षणानि कानि इति सर्वं वक्तुकामा अस्मि, किन्तु तदर्थं पुनः पृथक् कक्षा अपेक्षिता अस्ति। एषा साहित्यकक्षा नास्ति, केवलं कवेः औन्नत्यं, विशेषाः, कृतेः महत्वं सर्वं पठितुकामाः अत्र समागताः इति कृत्वा काव्यस्य विषयम्, आलङ्कारिकशास्त्रस्य विषयं सर्वमहम् अपाकरोमि इतः। अतः क्षन्तव्याहं, शास्त्रविषयान् अनुक्त्वा तेषां प्रस्तावनां करोमि इति अहं क्षमार्हः। ततश्च अद्यतनपाठविषये किञ्चित् वक्तव्यम्। संसिद्धता तु अहं बहुधा कृतवती, इतोपि अधिकं वक्तव्यम् अपि अस्ति। उदाहरणपूर्वकं, प्रदर्शनपूर्वकं सर्वं निदर्शनं कृत्वा अहं सर्वं विवरणं कर्तुम् इच्छामि, किन्तु किं करवाणि, समयाभावः एकः, प्राक्टिकालिटि इति,
सर्वं वक्तव्यं एव वचनेन एव तत्र विस्तारः कथं भवेत् इत्यपि प्रश्नः। अतः कश्चन केचन अंशाः भवद्भ्यः एव ते त्यक्ताः, भवन्तः एव तान् पठित्वा स्वयमेव ज्ञानं प्राप्नुवन्तु इति अहम् आशासे। इतः परं तथैव भविष्यति। कक्षात्रयं स्वीकृत्यापि कवेः महत्त्वस्य लेशमात्रमपि अहं वक्तुं न प्रभवामि इति यानि पुस्तकानि अहं पठितवती तत्र मया ज्ञातम्। अतः अद्य अहं स्थालीपुलाकन्यायेन एव किञ्चित् वदन्ती अग्रे गच्छामि इति चिन्तितवती। यावच्छक्ति यावन्तः अंशाः शक्याः तावन्तः पठ्यन्ते अद्य। एषः प्रथमः विषयः। अस्तु, अधुना पूर्वरङ्गमुक्त्वा अग्रे गच्छामि। अद्य षष्ठः कविः माघकविः। माघे सन्ति त्रयो गुणाः। दण्डी त्यक्तः अस्मिन् पाठ्यक्रमे। त्रयः कवयः एव आगताः तस्मात् श्लोकात्। उपमा कालिदासस्य सह पठितः। भारवेरर्थगौरवं पठितः सः अपि। अधुना मधुना दण्डिनः पदलालित्यम् इति कश्चन अन्यः गुणः, पदलालित्यगुणः अस्ति। दण्डिनं त्यक्त्वा वयं माघे सन्ति त्रयो गुणाः इति कृत्वा तस्य पुरतः गच्छामः। अहं प्रारम्भकक्षायां यान् अंशान् सर्वान् उक्तवती तान् सर्वान् प्रत्येकं कवेः विषये वक्तुम् अहं तत्र विजयं न प्राप्तवती, यतोहि सर्वा सामग्री न लब्धा। यावत् लब्धं तावता अहं प्रदर्शनं कृत्वा तत्सर्वं भवद्भ्यः समर्पितवती एव इति विनिवेदयामि। अस्तु, अस्य काव्यं वर्तते शिशुपालवधम् इति। यथा मध्ये लैग् भवति वा किमपि भवति, यथा मम वेगः अधिकः भवति चेत् अवश्यं मां सूचयन्तु इति प्रार्थये। चाट् माध्यमेन सूचयन्तु। अस्तु, सर्वप्रथमं कथाः शृणुमः। द्वे कथे अद्य स्वीकृते। तत्र माघस्य विषये केवलं दन्तकथाः एव, केवलं कर्णकथाः एव, यतोहि सः तस्य विषये किमपि अधिकं ज्ञायते, किन्तु माघः तत्र तस्य जीवनविशेषाः न प्रसिद्धाः। जन्मादिविषयाः, मुख्यविषयाः तु ज्ञायन्ते, किन्तु जीवनविषयाः अहं क्षन्तव्या। तत्र यदि चलच्चित्रं प्रदर्शयामि चेत् समस्या भवति इति कृत्वा अहं स्थगितवती अद्य, तथापि अहम् एकवारं दर्शयामि स्वां। पश्यन्तु, एवं यदि लाग् भवति चेत् अहं तत् स्थगितं करोमि। वदन्तु भवन्तः एव तत्र प्रमाणं मह्यम्। अस्तु, पुरातनप्रबन्धसङ्ग्रहः इति कश्चन ग्रन्थः अस्ति। तस्मिन् माघस्य कथा उल्लिखिता अस्ति, किन्तु कियत् प्रामाणिकमिति न ज्ञायते। माघः बहु प्रसिद्धः, बहु उत्तमः कविः आसीत्, सम्यक् लिखति स्म, किन्तु तस्य पिता, भारवेः पिता इव कदापि तं न श्लाघते स्म। अनेन विरक्तः माघः किं कृतवान्, तत् काव्यं स्वीकृत्य कतिपयदिनानि पाकगृहे स्थापितवान्। तस्य हस्तलिखितं भवति किल, तत् स्वीकृत्य पाकगृहे स्थापितवान्। तदानीं किं भवति, अनन्तरं कालावधिरनन्तरं तत् किं भवति, प्राचीनमिव तस्मिन् सर्वं डिपाजिट् भवति किल, तत्तेन तत्तु पुरातनमिव दृश्यते स्म। तत् आनीय पुनः पित्रे दर्शितवान्, एतत् पश्य काव्यं, पुरातनकाव्यम् इति। सः तत् पठित्वा, अहो सम्यक् अस्ति, कविता नाम इयं भवति इति सर्वं श्लाघं सः कृतवान्। त्वमपि एवमेव लिख, कियत् उत्तमं लिखितवान्,
तदानीं सः हसित एतत् मम एव अस्ति इति उक्तवान् सत्यम् उक्तवान् तदानीं तस्य पिता क्रुद्धः कः पिता आनन्दति चलितः पिता कः आनन्दति सः अपि न आनन्दितवान् सः उक्तवान् तव इतः परं काव्यलेखने शक्तिः नश्येत् इति शप्तवान् तव सीमा एतावदेव यथा तं लिखितवान् शिशुपालवधकाव्यं त्वं कृतवान् तावदेव अलम् अग्रे न गमिष्यसि इति पुनः तादृशमेव किञ्चित् घटितम् अग्रे वदामि किं घटितम् इति तदानीं पिता मृतः ततः अस्य जीवनं विलासमयं जातम् इति वा दानपूर्णं जातम् इति वा कृत्वा तस्य धनं नष्टम् अभवत् सः लिखितुम् किमपि लिखितुम् असमर्थः जातः किन्तु एतावत् यत् लिखितं तत्तु देशदेशान्तरेषु प्रसिद्धं जातम् इति प्रथमा कथा पुनः द्वितीया कथा अस्याः कथायाः भोजप्रबन्धः आधारः किन्तु यथा भारवेः विषये उक्तं तादृशं कालिदासस्य विषये अपि उक्तं किल तादृशमेव भोजप्रबन्धस्य तत्र प्रामाणिकता वक्तुं न शक्नुमः वयं प्रामाणिकताम् अतः केवलं कथां शृणुमः प्रामाणिक इत्यपि धियां स्थापयित्वा अस्तु माघः बहु धनाढ्यः बहु तेषां परिवारः अत्यन्तं किमुच्यते धनयुक्तः आसीत् बहु श्रीमन्तः आसन् ते प्रारम्भकाले अस्य ज्योतिषज्ञानम् धनाढ्यः भवति ततः सः निर्धनः भविष्यति इति उक्तवन्तः निर्धनतायाः कारणं तु दानशीलता अथवा विलासजीवनं वा वयं न जानीमः तत्र भेदाभिप्रायः अस्ति तस्यां कथायां किं भवति सः भोजप्रबन्धे भोजराजस्य आस्थानकविरासीत् अयम् आस्थानकविर्भूत्वा कुतः तावत् दुःखम् अनेन सोढम् इति न जाने सः धनं सर्वं तस्य लुप्तम् आसीत् अतः तस्य पत्नीं प्रेषयति राज्ञः समीपे सः स्वयं गन्तुं लज्जितः आसीत् गत्वा सा पृच्छति राजा धनमपि ददाति भूयः भूयः धनं ददाति प्रभूतं धनं तत् स्वीकृत्य बहिरागच्छति तदानीं याचकानाम् अयं दानी इति ज्ञात्वा याचकानां बहु दीर्घा पङ्क्तिरासीत् ते उत्सुकाः सन्तः मह्यम् एषः देयात् मह्यम् एषः धनं दास्यति इति आशाभावेन बद्धाः ते सर्वे तत्र आगताः समागतान् तान् दृष्ट्वा माघः चिन्तितवान् अहं तान् किमपि दातुं न शक्नोमि एतद् धनं सर्वेभ्यः अलं न भवति एतत् न पर्याप्तं न भवति इति विचिन्त्य तत्र एव हृदयघातं प्राप्य मृतवान् इति काचित् कथा अस्ति एवं दानशक्तिर्नास्ति इति कृत्वा सः मृतः अभवत् कथाद्वयं समाप्तम् अधुना अस्य संक्षेपेण कथा चत्वारिषु पुस्तकेषु तत्र अस्ति तेषां नाम अत्र लिखितमस्ति भोजेन अस्य गाढा मैत्री आसीत् सः भोजः प्रसिद्धः भोजराजः न भवितुम् अर्हति यतोहि अस्य माघस्य कालः अन्यः भोजस्य कालः अन्यः स्वयमेव लिखितवान् स्ववृत्तान्तं किञ्चित् सः एव स्वयं ज्ञापितवान् अस्ति वर्मलात् आम् सत्यं तदेव अहम् अत्र वाय्स् इस् ब्रेकिङ्ग् इति आगतमस्ति अहम् एतत् स्थगितं करोमि अस्तु राज्ञः नाम वर्मलातः इति वर्मलात नैव नैव भवत् तथा नास्ति वीडियो इस् ब्रेकिङ्ग् इति आगतं सर्वेषामपि चिन्ता नास्ति अस्तु वर्मलातः नाम राजा आसीत् यस्य महामन्त्री सुप्रभदेवः
सम्यक् नामानि श्रुण्वन्तु अद्य प्रश्नवेला अस्ति सुप्रभदेवः इति मंत्री आसीत् वर्मलातः नाम राजा आसीत् अयं मंत्री माधस्य पितामहः आसीत् सुप्रभदेवस्य पुत्रस्य नाम दत्तकः इति किन्तु सः अत्युत्तमः मनुजः अत्युत्तमः सर्वश्रेष्ठः मनुजः अस्य अपरं नाम सर्वाश्रयः इति सर्वेषां आश्रयभूतः सः इति कृत्वा तस्य नाम सर्वाश्रयः इति अपरं नाम आसीत् तस्य पुत्रः माघः द्वितीयपुत्रः आसीत् अस्तु अहम् अयं धनाढ्यकुले जातः एतत् सर्वं पैतृकसम्पत्तिरासीत् इति ज्ञायते पठन्तु अग्रे गच्छामः कश्चन जैनकविः आसीत् प्रभावकचरितं तत् अहं चत्वारिषु पुस्तकेषु इति उक्तवती किल ग्रन्थेषु तत् तेषु अन्यतममस्ति इदं तत्र माघस्य नाम तस्य पितुः नाम सर्वं तत्र लिखितमस्ति तत्र उल्लेखः अस्ति अस्य जन्मस्थानविषये कापि विप्रतिपत्तिर्नास्ति सः श्रीमाला इति श्रीभिन्नमाला अथवा श्रीमाला इति तत् स्थाननाम तत्र वास्तव्यः इति स्वयमेव लिखितवान् अतः कतिपय प्राचीनहस्तलिखितेषु तत् हस्तलेखेषु तत् दृश्यते अपि तत्र रैवतकपर्वतः नाम कश्चन पर्वतः अस्ति किं नाम रैवतकपर्वतः गुर्जरदेशे एव अस्ति तस्य पर्वतस्य अयम् एकस्मिन् सर्गे पूर्णसर्गे सः वर्णनं कृतवान् एतावत् अनुरागपूर्णं वर्णनं प्रादेशिकैः एव क्रियते यथा कस्मिंश्चित् क्षेत्रे कश्चन वसति चेत् तस्य तेन क्षेत्रेण सः अभिभूतः भवति अभिभूतो नाम ते तस्य वत्सलता वा मातृदेशः किल मातृभावना भवति तस्मिन् क्षेत्रे यद्यत् घटते अथवा भवति तत्सर्वं सर्वेण तेन सर्वेण अयं कविः प्रभावितः भवति इति पूर्वमपि उक्तवती तत् विस्मृत्य कदापि कवेः चरितं न पठितव्यम् इति अस्तु पुनः हुएन सांग इति कश्चन आसीत् सः चीनयात्री आसीत् सः अपि भीनमालनगरस्य प्रस्तावं कृतवान् स्कान्दपुराणे अपि श्रीमालमाहात्म्यम् इति प्रसङ्गः अस्ति नगरप्रस्तावतः एषः नगरः आसीत् सः बहु सुन्दरः नगरः आसीत् तत्र तत्र श्रेष्ठब्राह्मणाः वास्तुकला सर्वाधिकं ते अध्ययनं कुर्वन्ति स्म वास्तुपण्डिताः आसन् संस्कृतविद्याकेन्द्रम् आसीत् तत् सः प्रदेशः अत्र द्वारकापुरी वर्णनं करोति माघः तत्र श्रीमालप्रदेशः तादृशः आसीत् इति ज्ञायते सूर्यपूजा अपि बहु आसीत् तत्र सूर्यम् अधिकृत्य माघः अनेकान् श्लोकान् लिखितवान् इति तत्र सः एतावन्तः साक्ष्याधाराः सन्ति इति स एव विशेषः अस्तु अधुना कालनिर्णयः देशः तु गुर्जरप्रदेशः पुनः वदामि गुर्जरप्रदेशः श्रीभीनमाला अथवा श्रीमाला इति नगरस्य नाम अस्तु कालः भारवेः प्रभावः यः अपि उक्तं किल भारवेः प्रभावः सम्पूर्णः पतितः माघे बहवः विषयाः सन्ति तुलनात्मकानि अध्ययनानि अपि सन्ति भारविं माघं च अधिकृत्य अतः दृश्यते परवर्ती एव भारवेः परवर्ती इति ज्ञायते अधुना अहं तत्र शिलालेखानाम् अपि बहु योगदानं वर्तते यतोहि ते अपि समाचारं ददति कवीनां विषये तत्र अत्रापि कश्चन आसीत् वर्मलातः राजा आसीत् किल तस्य शिलालेखः वसन्तगढशिलालेखः इति किं नाम वसन्तगढशिलालेखः अथवा वसन्तपुरशिलालेखः गढ नाम तत् प्रादेशिकभाषायां पुरः इत्यर्थः तस्यां पुर्यां प्राप्तः तस्मात् प्राप्तः तस्याः प्राप्तः वर्मलातस्य कालः दत्तः
अतः तस्मात् 625 इति सामान्य वर्षशकस्य, यतोहि 682 इति विक्रम संवत आसीत्, अतः 625 इति माइनस 57 इति उक्तवती किल, माइनस तत् 625 सामान्य शकस्य कालिकस्य आसीत् शिलालेख। ततः पञ्चदश पञ्चाशत् वर्षेभ्यः पश्चात् किल वर्मलातस्य समकालिकः कः, माघस्य पितामहः। अधुना अयं पञ्चाशत् वर्षेभ्यः पश्चात् जीवितवान् इति वक्तुं शक्यते, यतोहि पितामह पदवीं प्राप्तुं पञ्चाशत् वर्षाः वा अपेक्षिताः इति चिन्तयामः। अथवा अतः 675 इति सामान्यशतवर्षः माघस्य निर्णीतः। पुनः सः काशिकया अपि किञ्चित् किञ्चित् वामनजयादित्यानां प्रस्तावं कृतवान्, अतः एवम् एतत् सर्वं भवन्तः पठितुं शक्नुवन्ति। सामान्यसंस्कृते एव अहं लिखितवती वामनस्य काव्यालङ्कारसूत्रे, पुनः आनन्दवर्धनस्य ध्वन्यालोके च अस्य श्लोकाः उद्धृताः, यतो उक्तवती किल उत्तमं काव्यमिति। अतः अधुना प्रश्नवेला अस्ति, चाट् मध्ये लिखन्तु। प्रथमः, माघस्य पितुः नाम दत्तक। करेक्ट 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 वेरी गुड दत्तक करेक्ट। नेक्स्ट, पितामहस्य नाम सुप्रभदेव इति, सुप्रभदेवः। बहु सम्यक् बहु सम्यक्। अस्तु अग्रे गच्छामः। तस्य पितामहः कस्य राज्ञः मन्त्री आसीत्? राज्ञः नाम आवश्यकं, महाराजस्य नाम वदन्तु। भोजः नास्ति, सत्यं, वर्मलातः इति, वर्मलातः। भोजः कस्य, कश्चन अन्यः तद् भोजप्रबन्धे उक्तं तावदेव, सा कथा प्रामाणिकी नास्ति। अस्तु पुनः, माघस्य जन्मनगरस्य नाम किम्? सः यत्र जन्म प्राप्तवान्, श्रीमाला अथवा भीनमाला, भीनमाला अथवा भिन्नमाला। ओके वेरी गुड, सम्यक् शृण्वन्ति भवन्तः सर्वे। गुजरात्, सत्यं, गुर्जरदेशे अस्ति, करेक्ट। पुनः, वर्मलातसम्बन्धस्य शिलालेखस्य किं नाम? प्रदेशस्य नाम अस्ति। ओ सम्यक्, करेक्ट, साधु। वसन्तपुर अथवा वसन्तगढ, वेरी गुड वेरी गुड, सर्वे सम्यक् लिखन्ति, धन्यवादाः। अधुना अग्रे गच्छामः, प्रश्नवेला समाप्ता। कवेः महत्त्वम् अधिकृत्य किञ्चित् वक्तुकाम, अत्र अन्यः विषयः वक्तव्यः। यथा पूर्वम् उक्तवती, यः कविः यं गुणम् अथवा यं विशेषं दर्शयति तत्र एव वयं बद्धदृष्टयः भवामः। अन्यत्र यदि पश्यामः, वै फिशस् डोण्ट् फ्लै, वै बर्ड्स् डोण्ट् स्विम् इति कश्चन आगतः तत्र वाट्साप् मध्ये, किञ्चन चित्रम् आगतं, तत्र उक्तं वै फिशस् डोण्ट् फ्लै वै एण्ड् बर्ड्स् डोण्ट् स्विम् इति। यत्र यः या परीक्षा कर्तव्या सा एव कर्तव्या। अत्र माघस्य विषये किं किं द्रष्टव्यमिति अत्र उच्यते, अतः अत्रैव कवेः विशेषत्वं भवति। अस्तु, अयं सर्वगामे पण्डितः, तत्र लेशोपि सन्देहः नास्ति, सन्देहलेशोपि नास्ति, कविश्च पण्डितश्च अस्ति। अस्य शास्त्रज्ञानं कुत्र कुत्र अस्ति इति पश्यन्तु, कति क्षेत्राणि सन्ति तत्र। वेदज्ञानं, कर्मकाण्डः, यज्ञनिर्वहणं, पौराणिकं, काव्यं, योगः, बौद्धं, साङ्ख्यं, राजनीतिः, वैद्यकशास्त्रं नाम आयुर्वेदः,
संगीतशास्त्रं कामशास्त्रं पाकशास्त्रं युद्धविद्यायास्तु अर्थः एव नास्ति तादृशं ज्ञानमस्य अस्ति अत्र यथा शक्ति अहं प्रदर्शितवती तत्र यत्र यत्र एते अंशाः इतोपि सर्वं लिखितव्यम् आसीत् किन्तु अत्र पूर्वमेव अहम् एकं वदामि अस्माकं स्टैंडर्ड स्लाइड साइज इति किञ्चित् भवति तस्मिन् एते एतावन्तः एव अक्षराणि लिखितव्यानि इति पूर्वनियमः अस्ति अहं सर्वं भग्नं कृतवती अस्मै पाठाय अतः क्षमां याचे किन्तु तत्र सामग्री दाने तु मम इष्टता अस्ति इष्टभावः अस्ति किन्तु तस्य सर्वस्य वचनपूर्वकं विवरणं तु अद्यावधि न शक्यते इति क्षमां याचे स्वयं पठन्तु सर्वमस्ति तत्र अस्तु अधुना कवेः महत्त्वम् इतोपि अग्रे पश्यामः तस्य भावप्रकाशन सम्पत् अधिका अस्ति कल्पनाशक्तिरपि अधिका अस्ति बहु कल्पते सम्यक् सम्यक् वयं तु एवं टेल् चिल्ड्रन् सः ऐन्स्टीन् वदति ऐन्स्टीन् इत्यस्य उक्तिरिति पठितं सः वदति टेल् युर् चिल्ड्रन् फोक् टेल्स् ओके अधिकं लोककथाः श्रावयन्तु एवं फेरि टेल्स् जानपदकथाः फेरि टेल्स् यत् ऊहासम्बद्धाः भवन्ति तान् श्रावयन्तु ताः कथाः श्रोतव्याः एव बालैः बाले यतोहि तत्र ऊहाशक्तिः वर्धते इति तत्र तादृशः अयं कविः अलङ्कारेषु बहु प्रीतिरस्ति अस्य पाण्डित्यप्रदर्शनं तु सर्वत्र दृश्यते किन्तु नेगेटिव् इति किमपि नास्ति तत्र नकारात्मकः प्रभावः नास्ति पाण्डित्यप्रदर्शनं दृष्ट्वापि अस्माकं हीनभावः कविं प्रति हीनभावः न भवति अस्माकं मनसि अहो कियत् पाण्डित्यमस्य इति आनन्दः एव जायते अगाधपाण्डित्यमस्ति सांसारिक अनुभवः अपि प्रशस्यः अस्ति राजनैतिक विषयान् सर्वान् सम्यक् लिखितवान् उपमा ददाति यत्र क्वचिदपि ददाति तस्य उपमानानि दृष्ट्वा आनन्दः जायते एवं काव्येषु माघः कविकालिदासः तत्र अन्या पङ्क्ति अस्ति कविकालिदासः इति सम्पूर्णं पद्यं मया न प्राप्तं यदि पश्यामि चेत् अवश्यं दास्यामि काव्येषु माघः इति तत् ख्यातिं प्राप्तवान् इतोपि माघे सन्ति त्रयो गुणाः इत्यस्य एकवारं पश्यामः तत्र उपमां एवं प्रदर्शितवान् सः येन घण्टामाघः इति तस्य नाम प्राप्तं प्रथमदिने यदि प्रश्नान् स्मरेयुः भवन्तः तस्मिन् दिने एषः प्रश्नः मया पृष्ट आसीत् सूर्यस्य विषये यदि स्मरन्ति तत्र मध्ये पर्वतः अस्ति पर्वतः गज इव अस्ति तत्र सूर्यः चन्द्रः तु द्वयोः पार्श्वयोः स्तः घण्टाद्वयम् इव दृश्यते तस्य पर्वतस्य तस्य गजस्य गजरूपिणः पर्वतस्य एवम् इति वदति उदयति विततोर्ध्वररश्मि रज्जाव हिमरुचौ हिमधाम्नि याति चास्तं वहति गिरिरयं विलम्बि घण्टाद्वय परिवारित वारणेन्द्रलीलाम् इति अत्र केवलं भावः मया ज्ञापितः प्रत्येकं पदस्य अनुवादं तु वक्तुं न प्रभवामि अर्थगौरवविषये पुनः उपमा कालिदासस्य भारवेः अर्थगौरवं तत्र भारवेः अर्थगौरवम् अधुना माघे कथं दृश्यते इति उक्तवती किल सर्वाः गुणाः सर्वेषु कविषु सन्ति किन्तु एकः गुणः विशेषतया तस्मिन् भाति इति भासते इति कृत्वा अधिकप्रकाशवन्तः एक प्रकाशवन्तं गुणम् अधिकृत्य वयं पाठं पठामः नारदेन कृता कृष्णप्रशंसा श्लोकसङ्ख्या दत्ता अस्ति तत्र सर्वाः सूक्तयः अपि यथा भारवेः किरातार्जुनीये सूक्तयः सन्ति तथा माघस्यापि बह्व्यः सूक्तयः सन्ति पुनः पदलालित्यस्य एकवारं पश्यामः मधुरया मधुबोधितमाधवी मधुसमृद्धि समेधितमेधया
मधुकरांगनया मुहुरुन्मदध्वनिभृताक्षरमुज्जगे इति पश्यन्तु श्रवणेनैव लालित्यं भाति मधुरया मधुबोधितमाधवी मकारेण अत्र लालित्यम् आनीतं पद्ये अस्तु अधुना कृतिपरिचयं पश्यामः कवेः विषये समाप्तः अंशः अधुना कृतिं पश्यामः कृतिर्नाम अत्र शिशुपालवधम् इति सः एकमात्रः ग्रन्थः एकमात्रं काव्यम् अनेन रचितं महाकाव्यवर्गे आगच्छति नाटकं नास्ति इति तद् वर्गः अपि बहु मुख्यः शिशुपालवधं नाम नाटकं वा काव्यं वा इति ज्ञातव्यम् एव भवति अत्र विंशति सर्गाः भवन्ति कति सर्गाः विंशति सर्गाः श्लोकाः 1650 श्लोकाः सन्ति 1650 टोटल् श्लोकाः महाभारतात् सभापर्वणः वस्तु स्वीकृतम् इयम् अध्यायसङ्ख्या तु मया पुस्तकात् साक्षात् लिखितं तत्र गीता प्रेस् एडिशन् वा तत् नास्ति अद्य अहं क्रास् चेक् कर्तुं समर्था नासम् अतः क्षन्तव्यं तस्मिन् पुस्तकात् अहम् उद्घाट्य लिखितवती श्रीमद्भागवतकथायां पुनः दशमस्कन्धे भागवतकथायां दशमस्कन्धे किल कृष्णकथा आगच्छति शिशुपालस्तु कृष्णसम्बन्धी पुरुषः यः तस्य हस्ते मरणं प्राप्तवान् तत्र अध्यायसङ्ख्या दत्ता अस्ति दशमस्कन्धे एषा कथा आगच्छति शिशुपालवधं काव्यं श्रीमद्भागवतकथायाः साम्यम् अधिकम् अस्ति कथया एव तुलनां कर्तुं शक्नुमः वयं तत्र बहवः अंशाः भागवतकथाम् अनुसृत्य भवन्ति इति अत्र पुनः मङ्गलाचरणं कथमस्ति साक्षात् मङ्गलाचरणम् अस्ति वस्तुनिर्देशपूर्वकम् एतत्तु नाटकेषु भवति मङ्गलाचरणादिकं नान्दी कथं भवेत् इति सर्वं नाटकेषु अस्ति किन्तु एवमेव अहं सूचनाय दत्तवती अत्र केवलं प्रार्थनाश्लोकः कोऽपि नास्ति साक्षात् वस्तुना एव प्रारभ्यते इति पुनः भारविः एकः ट्रेण्ड् सेटर् वर्तते किल अयं तस्य पन्थानः अयम् उत्तमं उन्नतत्वं सः नीतवान् माघः तस्य पन्थानः तस्य मार्गस्य अयम् एवं सूर्यः इव वक्तुं शक्यते अस्तु एक अंशस्तु अल्पः आसीत् अल्पीयांसम् अंशं स्वीकृत्य सः बहु विस्तारं कृतवान् इति इदमपि काव्यं श्री इति शब्देन प्रारभ्यते श्रियः पति श्रीमति शासितुं जगत् इति प्रारम्भः यदि काव्यानि पठन्ति यदि कविविषये जानन्ति चेत् तस्य प्रारम्भं श्लोकम् एकम् अवश्यं भवत्यः सर्वे अपि एवं कण्ठस्थं कुर्वन्तु कण्ठस्थीकरणेन अस्माकं कान्फिडेन्स् भवति आत्मविश्वासः भवति कवेः प्रति अस्माकं भावः अपि व्यज्यते कश्चन सुन्दरभावः सद्भावः अपि व्यज्यते कृतेः विशेषाः सर्वे यथा मल्लिनाथस्य पद्ये उक्ताः नेतास्मिन् यदुनन्दनः स भगवान् वीरप्रधानो रसः शृङ्गारादिविरङ्गवान् विजयते पूर्णा पुनर्वर्णना इन्द्रप्रस्थकमाद्युपाय विषयश्चैद्यावसादः फलम् धन्यो माघकविर्वयन्तु कृतिनः तत्सूक्ति संसेवनात् मल्लिनाथः कियत् नन्दति पश्यन्तु एतस्य काव्यस्य व्याख्यां कृत्वा सः स्वां धन्यं मन्यते वयं तु कृतिनः भवामः इति सः वदति कुतः सूक्ति संसेवनात् सूक्तयः सर्वाः सूक्ति नाम सम्यक् उक्तं यत् सा सूक्तिः नेता अस्मिन् यदुनन्दनः कृष्णः नायकः स भगवान् वीरः प्रधानः रसः शृङ्गारादिभिः अङ्गना विजयते वीरः प्रधानरसः पुनः शृङ्गार आदयः
रसाः सर्वे अंगरसाः सन्ति पुनः वर्णनापूर्ण वर्णनपूर्णा वर्तते कृतिः इन्द्रप्रस्थ एवं वस्तु उक्तम् तत्र इन्द्रप्रस्थगमनम् अर्जुनस्य पुनः चैद्य अवसादः न न क्षन्तव्य अर्जुनस्य न इन्द्रप्रस्थगमनम् अस्य कृष्णस्य तत्र युधिष्ठिरस्य राजसूययागाय आहूतः कृष्णः तत्र गच्छति विषयः अल्पः एव किन्तु तत्र वर्णनैः पूर्णं कृत्वा विंशति सर्गाः माघेन लिखिताः अस्तु दीर्घाः सर्गाः सन्ति एवं कृतेः टीकाकाराः अत्र लिखिताः स्वयं पठितुं शक्नुवन्ति अत्र विशेषतया मल्लिनाथस्य एव प्रस्तावः कर्तव्यः सर्वकषावा सर्वङ्कषावा न ज्ञातं मया अहं पठितवती यदि सर्वङ्कषा इति कुर्मः चेत् तत्र छन्दोभङ्गः भवति तत्र मल्लिनाथस्य एव पद्ये अस्ति किन्तु सर्वकषा इत्येव सः लिखितवान् अस्तु तदेव अहं स्वीकृतवती पुनः अन्यत्र सर्वङ्कषा इति लिखितमस्ति न जाने अहं क्षन्तव्या अस्मिन् विषये सः मल्लिनाथस्य विषये तु पूर्वमेव उक्तम् अत्र मुख्यस्त्रीपुरुषाः एते सन्ति श्रीकृष्णः नायकः तस्य लक्षणानि मधुरभाषी सः वाक्पटुः राजनीतिकुशलः शिशुपालः प्रतिनायकः अत्र यतोहि भारवेः नाटकस्य तु एतावत् तुलना कृता तत्र पुस्तकेषु इति अहं वारं वारं भारवीं स्मरामि अतः अर्जुनः आगच्छति मध्ये शिशुपालः श्रीकृष्णः अत्र स्तः तत्र अन्यानि पात्राणि एतानि सन्ति कवेः मतधर्मः अधुना पश्यामः सिम्पल् अस्ति एतत्तु सरलमेव अस्ति सः वैष्णवः इति भाति विष्णुविषयकम् अहम् अयं मया महाकाव्यं रचितवान् इति कृत्वा स्वयमेव सः स्वकाव्यं वदति लक्ष्मीपतेश्चरितकीर्तनमात्रचारु इदं काव्यं कुतः चारु अस्ति कुतः सुन्दरम् अस्ति इत्युक्ते लक्ष्मीपतेः चरितकीर्तनमात्रात् इति सः एव वदति लक्ष्मीपतिः कः विष्णुः विष्णोः चरितकीर्तनम् अत्र कृतमिति कारणेन एव इदं काव्यं चारु अस्ति इति सः स्वयमेव प्रकटयति इति कृत्वा तस्य इष्टदेवता विष्णुः वा कृष्णः वा इति वयं जानीमः मङ्गलाचरणं तत्र मङ्गलश्लोकरचना किमपि नास्ति यतोहि वस्तुनिर्देशः एव तत्र कृतः अधुना प्रश्नवेला एकस्मिन् पूर्णे सर्गे कस्य पर्वतस्य सुन्दरं वर्णनं माघेन कृतम् पर्वतस्य नाम वदन्तु सत्यं रैवतक पर्वतः रैवतस्न रैवतक रैवतक पर्वत वेरी गुड तस्य चतुर्थ सर्गे कृतमस्ति सर्गस्य संख्या चतुर्थः माघकाव्ये सर्गाः कति सन्ति सूपर् सम्यक् सम्यक् 20 22 न 20 विंशति अस्तु धन्यवादाः कथावस्तु महाभारतात् कस्मात् पर्वणः करेक्ट् सभापर्व वेरी गुड् सत्यं सभापर्व वेरी गुड् पुनः भागवतकथायां कस्मिन् स्कन्धे अस्ति शिशुपालवध दशमस्कन्धे सभापर्व द्वितीयः पर्वः द्वितीयं पर्व अस्ति अत्र अयं स्कन्धः तु दशमस्कन्धः भागवते स्मरन्तु सर्वे पुनः केन शब्देन काव्यं प्रारभ्यते सर्वे झट् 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 टक् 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 लिखन्ति आनन्दः अस्ति सम्यक् शृण्वन्ति आनन्दिता अस्मि अहम् अस्तु श्रीशब्देन साधु एते एव प्रश्नाः अग्रे प्रश्नाः न भविष्यन्ति तथापि भवन्तः श्रद्धान्विताः शृण्वन्तु इति अहं प्रार्थये
अधुना शैली चर्चा भाषा विशेषान् पश्यामः। तत्र अत्र प्रष्टुं किमपि न भवति यतो हि तत्र विषयः तु मुख्य विषयस्तु पूर्वमेव निर्गतः इति। अधुना काव्य विषये तस्य गहन अध्ययनं वयं कुर्मः। क्लिष्ट पदानि सन्ति, प्रयासपूर्ण गौडी शैली अस्ति। कालिदासस्य भारवेस्तु कालिदासस्य वैदर्भी भारवेः वैदर्भी सदृशा रीतिः, किन्तु अस्य तु गौडी एव। गौडी नाम क्लिष्टा शैली वर्तते। श्लेषः बहुधा उपयुक्तः, किन्तु पदलालित्यं पश्यन्तु तत्र गौडी शैली, किन्तु पदलालित्यं कथं मेन्टेन् कुर्वन्ति? एकत्र काठिन्यम् अस्ति भाव उद्गमे, भाव भाव प्रकटने काठिन्यम् अनुभवामः, पुनः पदलालित्यमपि तेन मेन्टेन् क्रियते। कथं संगीतात्मकता अपि अस्ति, पदेषु प्रसादगुणः अपि अस्ति। अधिकानि समस्तपदानि सन्ति, दीर्घाणि न सन्ति किन्तु समस्तपदानि अधिकानि दृश्यन्ते, न दीर्घाणि। अपात्रानुरूप शब्दावली, प्रतिपाद्यनुरूप पदप्रयोगः अनुरूपः। एषः बहु विशेषगुणः माघस्य, नवीनशब्दाः प्रयुक्ताः। अत्र अहं तत् विस्मृतवती, नवशब्दे नवसर्गे गते मागे नवशब्दो न विद्यते। एतत् एषः न योजितः, मया पुनः योजयामि। नवसर्गे गते मागे, माघं माघकाव्यस्य प्रथमनवसर्गाः पठिताश्चेत्, नवसर्गान् वयं पठामः चेत् सम्यक्तया, पुनः संस्कृतभाषायाम् एव नवशब्दः न भवति इव भाति। श्लाघः एव न भवति इति न, यतोहि संस्कृते शब्दस्य जनरेशन् पवर्, उत्पादनशक्तिः अधिका वर्तते संस्कृतभाषायां। नूतनशब्दानां उत्पादनं कर्तुं कदापि तत्र अन्तः न भवति, इट् विल् नेवर् एक्सास्ट् सा शक्तिः इति कृत्वा अहं तु एतत् न इच्छामि। दट्स् मै पर्सनल् ओपिनियन्। एषः तु केवलं श्लाघा प्रशंसार्थमेव उक्तः विषयः माघस्य, किन्तु नवीनशब्दाः सर्वदा संस्कृतेन उद्घाटितुं शक्नुमः एव। अद्यावधि अपि नूतनशब्दाः सृष्टाः भवन्ति एव। एवम् अस्तु, नवसर्गगते मागे नवशब्दो न विद्यते इति वयं तथा सूक्तिर्वर्तते। पुनः नवीनशब्दानां सः व्याकरणपाण्डित्यं व्यञ्जयन् नवीनशब्दान् सः रचितवान्। केवलं कृष्णाय 75 पर्यायपदानि प्रयुक्तानि, केवलं कृष्णाय। ततश्च सूर्यविषये अपि यत्र ये दीर्घवर्णनं तत्र करोति, एकत्र कुर्वन् एकमपि नामं रिपीट् न करोति, पुनरावृत्तिर्न भवति एकस्यापि सूर्यस्य नाम्नः, पुनरावृत्तिर्न भवति। चिन्तयन्तु, एतत् काव्यमस्ति, ह्यः एव वक्तुकाम् आसम्। एतत् काव्यं, काव्यं नाम छन्द, छन्दसि पद्यानि बद्धानि। प्रथमविषयः पदबन्धः, ततः भावः व्यञ्जनीयः। एवं यत्किमपि पदाडम्बराय श्लोकान् न लिखन्ति, भावाभिव्यक्तये श्लोकान् लिखन्ति किल, भावाभिव्यक्तिः एकः विषयः। पुनः पदलालित्यम्, अर्थगाम्भीर्यम्, अलङ्काराः, छन्दांसि, एतानि सर्वाणि मनसि निधाय लिखितव्यं भवति। कथासम्बद्धता भवेत्, शब्दानां चयनं तादृशं कर्तव्यं यथा पदलालित्यादिकं सर्वं भवेत्। छन्दांसि भवन्तः यदि पश्यन्ति चेत् वृत्तरत्नाकरे, वृत्तरत्नाकरे कति छन्दांसि दत्तानि, तानि सर्वाणि अनेन प्रयुक्तानि प्रायः। सः तत्र कथं ते कुर्वन्ति इति एकम् अनुष्टुप् श्लोकं रचयित्वा पश्यन्तु भवन्तः। एकं श्लोके षष्ठं लघु ज्ञेयं, सर्वत्र लघु पञ्चमं, द्विजतुः पादयोः ह्रस्वं, सप्तमं दीर्घम् अन्ययोः इति। केवलं 5, 6, 7 इति अक्षराणि सन्ति किल पादे, प्रत्येकं श्लोकपादे अष्ट अक्षराणि सन्ति। तत्र केवलं पञ्चम षष्ठः पुनः सप्तमस्य, केवलं तत्रैव नियमः उक्तः, 1, 2, 3, 4 एण्ड् 8
तत्र एतेषु अक्षरेषु कोऽपि नियमः एव नास्ति तादृशं स्वातन्त्र्यं दत्तम् अनुष्टुप् रचनायां तत् केवलम् एतम् एनं नियमं पाठयित्वा एवं परिपालयित्वा परिपाल्य लिखन्तु एकं श्लोकं चालेञ्ज् तदानीमेव ज्ञायते एतेषां प्रयासः कियान् श्लाघ्यः वारं वारं कुतः उच्यते तावत् प्रत्येकं कवेः विषये इति तदानीं ज्ञायते अस्तु पाण्डित्यप्रदर्शनाय शब्दप्रयोगः अप्रचलितानां काव्ये कदापि प्रचलितशब्दाः एव लिखितव्याः किन्तु अयम् अन्यस्मै प्रयोजनाय लिखितवान् इति कृत्वा शब्दानां प्रयुक्तौ बहु काठिन्यम् अनुभूयते अस्माभिः अस्तु अधुना अग्रे गच्छामः मुख्यरसाः अलङ्काराश्च मुख्यरसः तु अङ्गिरसः वीरः दानवीरः दयावीरः ओके भवन्तः एव प्रश्नवेला भविष्यति इति कृत्वा सर्वं स्मरन्तु अहं न पृच्छामि किन्तु भवन्तः स्मरन्तु दानवीरः दयावीरः च अङ्गिरसः पुनः अङ्गरसाः शृङ्गारः रौद्रः भयानकः शृङ्गारसस्य प्राधान्यम् अधिकं वर्तते षट् सर्गेषु व्याप्तं भारवेः तु सर्गद्वये एव माघस्य तु षट् सर्गेषु शृङ्गाररसः अस्ति असोढ्यमेव भवति वयं सोढुं न शक्नुमः अस्तु असह्यम् इति वक्तव्यं क्षन्तव्यं वयं सोढुं न शक्नुमः इति अस्तु वीररसमध्येपि शृङ्गाररससन्निवेशं करोति अत्र अस्य एवं बुद्धिरस्ति किं कुर्मः अस्तु अलङ्काराः कति प्रयुक्ताः इति पश्यन्तु शब्दालङ्काराः सन्ति यमकप्रयोगः अधिकः श्लेषः विरुपु इत्युच्यते तेलुगुभाषायां ब्रेकिङ्ग् दट् शब्दस्तु एक एव किन्तु एकविधं भग्न तत् भग्नं न सन्धिविच्छेदं कुर्मः तु एकः अर्थः आगच्छति अपरविधं कुर्मः तु अपरः अर्थः आगच्छति तादृशं श्लेषः पन् इति उच्यते पुनः अनुप्रासः नाम शब्दानां रिपिटेशन् गुणः इति उक्तवती पुनरावृत्तिः आगच्छति किल ध्वनेः तत्र ध्वनिमधिकृत्य अनुप्रासः भवति शब्दालङ्कारः चित्रालङ्काराः अपि सन्ति उपमानां तु क्षेत्रं व्यापकं यतोहि दीर्घं काव्यं किल उपमानानि अधिकानि एव भवन्ति तत्र प्रकृति एते विषयाः उपमालङ्काराः किं किं वस्तु अधिकृत्य लिखिताः इति प्रकृतिः शास्त्र उपमानानि सन्ति लोकस्य उपमानानि अन्तःकथा इत्यादयः सर्वे उपमाविषयाः सन्ति अस्तु चित्रकाव्यबन्धविषये भारवेः अहं प्रदर्शितवती पूर्वमेव अत्र अधिक किमपि न मया एवं दर्शितं केवलं सर्गस्य नाम किं किं तत्र चित्रकाव्यम् अस्ति इति तत्र नाम लिखितवती स्वयमेव पश्यन्तु यतोहि इदं अयं विषयस्तु पुनः विषयान्तरं भविष्यति इति कृत्वा शास्त्रविषयं भविष्यति इति कृत्वा अहम् अधिकं न वदामि केवलं पठतु अत्र एकमेव उदाहरणरूपेण प्रदर्शितुम् इच्छामि तत्र अर्धप्रतिलोमयमकः इति कश्चन अस्ति अर्धप्रतिलोमयमकः प्रतिलोम नाम उल्टा रिवर्स् एवं अर्ध नाम अर्धभागः कथं भवति तत् पश्यामः विदितं दिविकेनीके तम्यातं निजिताजिनी विगदं गविरोद्धारो योद्धायो नतिमेतिनः इति वदति अत्र विदितम् इति अस्ति दिवि इति अस्ति पश्यन्तु विदि दिवि अर्धमेव स्वीकृतं पदात् अर्धभागः एव स्वीकृतः प्रतिलोमः कृतः अक्षराणि परिवृत्तानि सन्ति के नीके इदं तु सामान्यं तं यातं निजिताजिनि जिनि इति अत्र प्रतिलोमः अस्ति विगदं गवि विग इत्यस्ति गवि इत्यस्ति रोद्धारो योद्धा यो नतिमेतिनः नतिमेतिनः विलोमं पठन्तु नः इति अस्ति किन्तु नतिमेति एवम् अर्थः एवं केवलं तस्य
यतोहि भगिनी पृष्टवती किल तत्र केवलं नाम उच्यते वा कवेः काव्यमपि तत्र रसास्वादनमपि भवति वा इति अतः तस्य एव विशेषतया अहं योजितवती एतत् नो चेत् समयस्तु न भवति इति स्मरन्तु सर्वदा हा छन्दांसि अत्यधिकं वैविध्यमस्ति कः कः किं किं छन्दं कुत्र कुत्र छन्दः कुत्र कुत्र प्रयुक्तम् इति पश्यन्तु अनुष्टुप् वंशस्थम् उपजातिः वसन्ततिलक नामोच्चारणेनैव अद्य कक्षा समाप्यते एव भाति पुष्पिताग्र द्वित्रविलम्बितं रथोद्गता उद्गता क्षन्तव्याहं भारवेः पाठे उद्गाता इति लिखितवती तत् अहं पुनः परिमार्जयामि अपाकरोमि तत् उद्गता इति तस्य छन्दः नाम छन्दसः नाम अस्तु चतुर्थे सर्गे पुनः अत्र पश्यन्तु 2, 19, 1, 3, 12 सर्वं लिखितं किल तत्र चतुर्थ सर्गः नास्ति चतुर्थ सर्गे किं कृतवान् 22 द्वाविंशति छन्दसां प्रयोगं कृतवान् सः डिफरेंट छन्दः पृथक्तया स्थापितवान् मुख्यछन्दः एकः भवति पुनः छन्दसां भिन्नत्वमपि भवति एतानि परिवृज्य अत्र पश्यन्तु परिवर्ज्य अपि एतावन्ति छन्दांसि पुनः लिखितानि तत्र नूतनानि पृथ्वी प्रभा तोटकम् आर्या शिखरिणी हरिणी तस्मिन् नास्ति पृथक् यत् प्रत्येकं सर्गे मुख्यं छन्दः भवेत् तत्र अन्यत् पुनः विविधछन्दांसि इतोपि अधिकानि प्रयुक्तानि इति पश्यन्तु तस्य कियत् प्रतिभा कियन्ति कियती प्रतिभा अस्ति पश्यन्तु एकवारं एवं वचनेषु तत् पठामः चेदेव केवलं व्याख्यासहितं वयं पठामः चेदेव आनन्दः भवति शब्दभण्डारः नाम कलेक्षन् तत्र सङ्ग्रहः इति अर्थः तस्य माघस्य शब्दसङ्ग्रहः वि हेव् अवर् एक्टिव् वोकाबुलरी पासिव् वोकाबुलरी इति उच्यते अस्माकं शब्दज्ञानम् अस्माकं ज्ञाने कति शब्दाः सन्ति वयं प्रयोगे कति शब्दान् प्रयोगं कुर्मः इति सर्वेषां तत्र टालेंट अधिकृत्य भवति प्रतिभाम् अधिकृत्य जनेषु सा संख्या परिवर्तते माघस्य बहु अधिका शब्दज्ञानं वर्तते बहवः शब्दाः तेन प्रयुक्ताः अस्तु वर्णनं कथमस्ति इति पश्यामः स्वाभाविकं वर्णनं करोति अत्र माघः किं करोति प्रत्येकं विषयं स्वीकृत्य मानवरूपं पर्सोनिफिकेशन् इति उच्यते आङ्ग्लभाषायां मानव भावैः अनुरूपमेव चारुचित्रणं करोति मानवतां प्रदर्शयति यथा नद्यः सन्ति ताः पुत्र्यः इति वदति नद्यः पुत्र्यः पुत्री नाम मानवेषु भवति किल तादृशं सः सर्वं कल्पनां करोति अत्र वर्ण्यवस्तूनि कानि कानि चितानि इति पश्यन्तु तेनापि कक्षा समाप्येत अद्य पर्वतः ऋतुः चन्द्रोदयः सूर्योदयः किं त्यक्तवान् सः किमपि न त्यक्तवान् सर्वमस्ति पुनः मानवीकरणं कथं कृतम् इति के के विषयाः मानवीकृताः हंसाः पुष्पाः पुष्पाणि लतादीनि सर्वाणि कृतानि नैसर्गिकवस्तूनां घटनानामपि मानवाः इव उपमानाः दत्ताः तत्र अस्तु समकालिकसमाजः कथमासीत् सुखमयमासीत् जीवनं तादृशं जीवनं भवेत् सर्वेषां यथा माघस्य काव्ये दृश्यते महान् आदरः आसीत् ब्राह्मणेभ्यः तत्र विसर्गः लुप्तः क्षन्तव्य गुरुशिष्यसम्बन्धेषु मधुरत्वमासीत् तत्र शिशु नाम शिशुपालवधं काव्यं तत्र श्लोकसङ्ख्या अपि दत्ता अस्ति वैवाहिकव्यवस्था दृढा आसीत् गोत्रभिद् इति शब्दः पत्ये नाम पतिः गोत्रभिद् इति भिन्नगोत्रेषु विवाहः जातः जायते स्म स्त्रियः पत्नीधर्मं सम्यक् निर्वहन्ति स्म स्त्रीणाम् आभरणानामपि उल्लेखः अस्ति काव्ये सती प्रथा आसीत् स्त्रियः युद्धाय पत्या सह गच्छन्ति स्म एषः विषयः स्त्रियः मा वदन्तु तस्मिन् काले स्त्रीणां स्वातन्त्र्यं नासीत् इति पुनः कदापि मा चिन्तयन्तु काव्यानि पठामश्चेत् सम्यक् ज्ञायते सामाजिकस्थितिः तादृशः स्त्रियः आसन् तान् ताः पश्यन्तु गृहकार्याणि अपि कुर्वन्ति तत्रापि कुशलिन्यः पुनः सङ्गीतादिशास्त्राणि अपि ते शिक्षन्ते स्म अधुना युद्धानाम् अपि तत्र विद्या अपि प्राप्नुवन्ति स्म विद्याः अपि सर्वाः प्राप्नुवन्ति स्म युद्धाय अपि गच्छन्ति स्म पश्यन्तु तत्र कः वदति स्वातन्त्र्यं नासीत् इति
अस्तु अधुना अन्य कवीना अभिप्रायः माघाय माघे मेघे गतं वयः इति मेघदूतस्य प्रस्तावनायाम् अहम् उक्तवती। अधुना माघकाव्यस्य अपि अधुना प्रस्तावः अस्ति। मल्लिनाथः उक्तवान् माघस्य काव्ये शब्दान् उद्घाट्य तस्य अर्थं प्रकटीकृत्य वयम् आनन्दं प्राप्नुमः तदानीं बहु समयः अपेक्षते तदर्थं अर्धं वयः तत्रैव गतः इति गतम् इति। अस्तु नवसर्गगते मागे नवशब्दो न विद्यते अत्र आगतमस्ति। तावद्भा भारवेर्भाति यावन्माघस्य नोदयः इति कश्चन अन्यः उक्तिः अस्ति। अन्यः काचन अन्या उक्तिरस्ति तावत् भा भारवेः भाति नाम भारवेः यशः तावदेव अभवत् यावत् माघः नागत् माघस्य आगमनानन्तरं कोऽपि भारवीं न पठति माघमेव पठति इति तत्र अभिप्रायः। माघो माघ इवाशेषः क्षमः कम्पयितुं जगत् श्लेषा मोदभरं चापि श्लेष आमोदभरं चापि स्वभावयितुम् ईश्वरः सम्भावयितुम् ईश्वरः इति कश्चन लिखितवान् अस्य उक्तेः कः उक्तवान् इति अहं न जाने वक्ता कः इति। एवं राजशेखर अपि उक्तवान् किमपि पुनः एवं पश्चात् कालिकेषु कवेः प्रभावः नैषधीयचरितस्य रचयितरि श्रीहर्षकवौ अस्य प्रभावः साक्षात् दृश्यते। अन्ये कवयः न लब्धाः मया दृष्टवती अहं परिशीलितवती क्वचिदपि न लब्धम् अहं तावती ज्ञानवती नास्मि स्वयमेव एतत् सर्वं लिखितुम् अहं समर्था नास्मि पठित्वा लिखितवती पुस्तकेभ्यः तत्र किमपि न प्राप्तमिति अहम् एकः एव कविः मया लब्धः अतः तस्य अस्तु अत्र इन्फ्लिप्नेट् मध्ये शोधगङ्गायां माघविषये बहु अल्पम् अस्ति अधिकं नास्ति किन्तु अस्ति प्रायः अस्य काव्य शिशुपालवधम् इत्यपि तत्र अन्विष्यन्तु अहं तु माघनाम्ना एव अन्विष्टवती शिशुपालवधनाम्नापि एकवारम् अन्वेषणं कुर्वन्तु अवश्यं लभ्येत। पुनः देशकालौ भाषा अलङ्काराः राजनीतितत्त्वानि माघकाव्ये यत्किमपि लभ्यते तदधिकृत्य परिशीलनं परिशोधनं कर्तुं एते विषयाः चिताः इति। अस्तु एतानि पुस्तकानि सन्ति पुनः एते सूक्तयः पश्यन्तु सूक्तीः अहं बहु इच्छामि सर्वान् अपि अत्र विवृणोमि इत्येव मम धीरस्ति किन्तु समयः न अधुना पश्यन्तु समयः अतीयमानः अस्ति एकवारं भवन्तः सर्वे अत्र श्लोकसङ्ख्या दत्ता अत एव भवन्तः स्वयमेव पठितुं शक्नुवन्ति। सर्वः स्वार्थं प्रतीहते समीहते इत्यपि अस्ति पाठः तत्र पुनः अहम् एकं वक्तुम् इच्छामि अत्र मह्यं बहु रोचते अहं शिशुपालवधकाव्यं मम एम् ए सिलबस् मध्ये आसीत् प्रथमवर्षे द्वितीयसर्गः आसीत् तत्र अस्ति अयं श्लोकः अद्यापि अहं स्मरामि अमुं श्लोकं मम आचार्यः पाठितवान् यत् सः अपि सम्यक् पाठितवान् अहं बलरामस्य उक्तिः वर्तते यावत् अहं स्मरामि बलरामः वदति सः पादाहतं यदुत्थाय मूर्धानम् अधिरोहति स्वस्थादेव अपमाने देहिनस्तद्वरं गजः। अहं पुनः परिष्कारं करिष्यामि कश्चित् दोषः अस्ति तत्र एकवारं दृष्ट्वा तत्र भावं वदामि यदा वयं चलामः धूलिः अस्ति तत्र धूलौ चलामः चेत् अस्माकं पादैः पादाभ्याम् आहता भूत्वा धूलिः उत्तिष्ठति उत्थाय किं करोति अस्माकं मूर्धानम् अस्माकं मूर्ध्नि शिरसि आगत्य तिष्ठति वयं पादैः तम् आहतं कृतवन्तः इति क्रोधेन प्रतिशोधेन धूलिः आगत्य शिरसि तिष्ठति। वयं मनुष्याः धूलेः एव तावत् एवं प्रतिशोधभावः तावान् भवति मनुष्यस्य कियान् भवेत् इति बलरामः पृच्छति। अतः अस्म अपमानान् न सोढव्यम् अपमानान् कदापि
एवं सहनभावेन न द्रष्टव्यम् इति सः तत्र उपदिशति कस्मै उपदिशति सः कः आगच्छति कस्य सम्भाषणम् उद्धवः भवति श्रीकृष्णः एव आह्वयति श्रीकृष्णः एव आह्वयति बलराममपि उद्धवमपि आनयति तत्र बलरामस्य तत्र वाक्षु एषः श्लोकः आगच्छति अस्तु इतः मम कक्षा समाप्ता अस्ति यावत् अहं वक्तुकामासं तावत् उक्तवती एतान् सूक्ति एताः सूक्तिः तु भवन्तः स्वयं पठन्तु इति काम अस्तु शुभम् अधुना भवतां प्रश्नानां कृते समयः अस्ति हस्तम् उत्थापयन्तु अहम् अन्म्यूट् करोमि नो चेत् चाट् मध्ये लिखन्तु पठित्वा अहं समाधानं ददामि अपि मम वाणी श्रूयते कोऽपि नो चेत् कोऽपि प्रश्नः एव नास्ति इति मन्ये किशोर आचार्य भ्रातः वदतु नमांसि महोदय नमांसि प्रश्नमस्ति गौरी शैली विषये किञ्चित् गातुम् इच्छामि गौडी शैली गौडी पांचाली वैदर्भी इति वर्तते वैदर्भी नाम सरला शैली वर्तते पांचाली नाम किञ्चित् मध्य स्थायी शैली वर्तते गौडी नाम बहु क्लिष्टा तत्र समासाः अधिकाः भवन्ति कठोर शब्दाः भवन्ति पुनः श्लेष इत्यादिकं भावप्रकटनाय यावत् क्लिष्टता यावती क्लिष्टता भवेत् तावत् सर्वं भवति तत्र अलङ्काराणां बाहुल्यमपि अस्ति समासानां बाहुल्यम् अस्ति पदबन्धाः चित्रकाव्यानि सर्वं भवति तदेव सा एव शैली गौडी शैली इति धन्यवादः अस्तु तर्हि अन्य प्रश्नाः न सन्ति भाति विरमामि स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् नमो नमः यदि मया दोषाः आचरिताः भाषायां तर्हि तान् न स्वीकुर्वन्तु इति वारं वारं प्रार्थये यावत् शक्ति नेतृष्टं वदामि इति प्रयत्नं करोमि तथापि दोषाः भवन्ति एव क्षन्तव्याहम् अस्तु विरमामि पुनः कक्षा सोमवासरे भविष्यति सोमवासरे मुन्यः अन्यं कविं स्वीकृत्य पठिष्यामः तावत् पर्यन्तम् अवश्यमहं तत् सामग्रीविषये अपि तत्र आरोपणे कोऽपि समस्या जाता कापि अहम् एकवारं दृष्ट्वा तत् सम्यक् करिष्यामि वीकेण्ड् भवति किल शनिवासरे रविवासरे अवश्यं पठन्तु एकवारं पठित्वा आगच्छन्तु अस्तु नमो नमः